नमः सर्वेभ्यः। स्वागतं प्रभातवार्ता कार्यक्रमे। भवतः सूत्रधार अस्मि बालकृष्ण कौशिक। अद्य दिनाङ्कस्ति मंगलवासरः 27 मई मासस्य 2025 वर्षे। आगच्छतु अद्य याः मुख्यवार्ताः सन्ति ताः पश्याम। जयपुर कारागृहकाण्ड। जयपुरनगरस्य केन्द्रीयकारागृहात् अत्याश्चर्यजनकं प्रकरण प्राप्तम्। किञ्चित् बन्दिनः चिकित्साया नाम्ना मिथ्यापत्रं कृत्वा विश्रान्त्या कृते होटल स्थले स्थातव्यम् इत्येवं कुर्वन्तः दृष्टाः। एतस्मिन् प्रकरणे 13 जनाः गृहीताः। तेषु 4 बन्दिनः 5 च पुलिसकर्मिणः सन्ति। अन्वेषणं प्रवर्तमानम् अस्ति। रणथम्भोरे नूतना व्याघ्री स्थापिता। रणथम्भोर दुर्गे कंटी इत्याख्याया व्याघ्र्या अपसारणं कृत्वा नूतना व्याघ्री स्थापिता। किन्तु मानववन्यजीव संघर्ष अपि तत्र वर्तमानः अस्ति। वन विभागेन सत्त निरीक्षणं क्रियते। गुरुत्वाकर्षण विषये राज्यपालस्य भाषणम्। सूत्रधार राज्यपाल हरिभाऊ बगडे महोदय एका दीक्षांत समारंभे उक्तवान्। भारतीय गणितज्ञ भास्कराचार्य न्यूटन पूर्वमेव गुरुत्वाकर्षण तत्त्व ज्ञातवान् इति। एषा वार्ता समाजमाध्यमेषु चर्चायामागता। मौसम मुंबई नगरे तीव्रवृष्ट्या। भारतीय मौसम विभागेन मुंबईनगरे तीव्रवृष्टे कृते लाल सूचना प्रदत्ता अस्ति। अद्य प्रातः 8:00 पर्यन्तं महावृष्टे संभावना अस्ति। नागरिकाः गृहे स्थातव्यम् इत्यस्ति निर्देशः। क्रीडावार्ता IPL 2025। क्रिकेट क्रीडायां पंजाब किंग्स इति संघः मुंबई इंडियंस इति दलं विजित्य शीर्षद्वयं मध्ये स्थानं प्राप्तवान्। जोश इंग्लिश च प्रियंश आर्य च उत्कृष्ट प्रदर्शनं कृतवन्तौ। सः दल विजयोत्सवस्य प्रमुख दावेदार इत्येव दृश्यते। आन्तर्राष्ट्रीय वार्ता लिवरपूल नगरे दुर्घटना। इंग्लैंड देशीय लिवरपूल नगरे विजयोत्सवे एक वाहन जनसमूह प्रति प्रविष्टम्। अनेकाः जनाः आहताः। पुलिस विभागेन एक संदिग्धः पुरुषः गृहीतः। तत्र अन्वेषणम् आरब्धम्। एता आसन् अद्य प्रातःकाले प्राप्ताः मुख्यवार्ताः। पुनः अपराह्णे सायं च ताजावार्ताभिः सह आगमिष्यामः। यावत् तावत् अहं बालकृष्ण कौशिक विसर्जयामि। धन्यवादः। शुभ दिवसः भवतु।